सृष्टं त्वयैव जगदेतदशेषमीश रक्षाविधिश्च विधिगोचरतावकीनः संहारशक्तिरपि शङ्करकिङ्करीते श्रीशैलशेखर विभो तव सुप्रभातम् एकस्त्वमेव बहुधा भवभासि लोके निःशङ्कधीवृषभकेतनमल्लिनाथ श्रीभ्रामरी प्रियसुखाश्रयलोकनाथ श्रीशैलशेखर विभो तव सुप्रभातम् पातालगङ्गजलमज्जन निर्मलाङ्गाः भस्मत्रिपुण्डसमलङ्कृतफालभागाः गायन्ति देवमुनिभक्तजना भवन्तम् श्रीमल्लिकार्जुन विभो तव सुप्रभातम् सारस्वताम्बुयुत भोगवती श्रितायाः ब्रह्मेश विष्णुगिरिचुम्बित कृष्णवेण्याः सोपानमार्गमधिरुह्य भजन्ति भक्ताः श्रीमल्लिकार्जुन विभो तव सुप्रभातम् श्रीमल्लिकार्जुन महेश्वर सुप्रभात स्तोत्रम् पठन्ति भुवि ये मनुजाः प्रभाते ते सर्वसौख्यमनुभूय परानवाप्यम् श्रीशाम्भवं पदमवाप्य मुदं लभन्ते।